ययोः पीठायन्ते विबुधमुकुटीनां पटलिकाः ययोः सौधायन्ते स्वयमुदयभाजो भणितयः ययोर्दासायन्ते सरसिजभवाद्याः चरणयोः तयोर्मे कामाक्ष्याः दिनमनुवरीवर्तुहृदयं नयन्ती सङ्कोचं सरसिजरुचं दिक्परिसरे सृजन्ती लौहित्यं नखकिरणचन्द्रार्धखचिता कवीन्द्राणां हृत्कैरवविकसनोद्योगजननी स्फुरन्ती कामाक्ष्याः चरणरुचिसन्ध्या विजयते विरावैर्माञ्जीरैः किमपि कथयन्तीव मधुरं पुरस्तादानम्रे पुरविजयिनी स्मेरवदने वयस्येव प्रौढा शिथिलयति या प्रेमकलहप्ररोहं कामाक्ष्याः चरणयुगळी सा विजयते सुपर्वस्त्रीलोलालकपरिचितं षट्पदकुलैः स्फुरल्लाक्षारागं तरुणतरणी ज्योतिररुणैः भृतं कान्त्यं भोभिः विसृमरमरन्दैः सरसिजैः विधत्ते कामाक्ष्याः चरणयुगलं बन्धुपदवीं रजसंसर्गेऽपि स्थितम् अरजसामेव हृदये परं रक्तत्वेन स्थितमपि विरक्तैकशरणम् अलभ्यं मन्दानां दधदपि सदा मन्दगतितां विधत्ते कामाक्ष्याः चरणयुगम् आश्चर्यलहरीं जटाला।